श्री सचिदानंद सदगुरु साईनाथ महाराज की जय हे अपन पे करो भवन से हारते करो साल से आरते करो भवन से हारते उठा उठाओ उठा बंधवन

and i have

I <singing>

yeah mm -hmm. mm -hmm. दरिद्रे वेदो मनाय देव जय, जय देव सर्व देवा사에 나தா পদಪದನ ಕಭಾವೇ ಪರมายಾ ಮೋಹಿತನ ಭೋತನ ಧನಿವಾವೇತ್ವಮಯ ಸಕಲಾಂಘ ಸಂಕಟ ನಿರ್ಸಾವೇೈ ಜೈ ಶ್ರೀ ನಾರಾಯಣ ದ್ವದ್ರ ಜಗಶನಾನೇ ಗಾಯೇ ಜಯ ದೇವಾ ಜಯ ದೇವಾ ಕೌದೋತಾಹೋತಾಯ

हरि ओम् यज्ञ यज्ञमय याद्ने नन्दवा स्थानि धर्माणि प्रथमान्यासन् हे हराकम् अयमास चन्द्र यत्र गुरु साध्या सन्धि देवाः ॐ राजाधि राजा यज्ञवृदयः सार नमो वयं वै श्रवणाय परमहे समे कामानकामकामाय मयः कामेश्वरो वै श्रवणो दधातु वै वैश्रवण भोज्य स्वरा जमरा जम पार मे हमारा जमारा जमा समर्या सार्वभम स्वरवा ये समुद्र मर्यादाया हे करा श लोको दितो मरुतः परिवेष्टारो मरुतस्या भगृह आ का विश्वदस्य काम प्रे विश्ववे देवा सभा सदयते दे श्रीनारायण वासुदेवाय सचिलानन्द सद्गुरु महाराज श्री जय అనందదే కజే రే స్వా కజే రే నవ్య అనంద ముఖా దా నే नमस्कार साष्टा दसरे साहि मा स्वरावे मरे पा मधाने भाव्य पुरावे तरे माठे स्वभाव्य तरा वे जगाता ऋणे माय ताता नमस्कार साष्टा दस वसे यो सदा वया सङ्करे दिसे आन्यलोकाः परिजो जनालाः परियांदरे ज्यान कैवल्यदाः नमस्कार जाष्टाः बिस्केशाहि नाधाः बराला धराजल महामान बाजाः भूत साचाः धरूसाहि प्रेमाः गड़ाया अहन ष्टाल धसरे ने करे सा न पान्यवाला करा वे अमा धन्य चुम्बनगाला मुखे घाल प्रेम करा ग्रशकार साष्टा दसरे ਜਾ ਪਦਵੰਦ ਕਾ ਤੇ ਸੁਭਾ ਦੇ ਖਾਤ ਸਮਾਨਤਵ ਦੇ ਤੇ ਕਰਿਆਗਾ ਦੇ ਰਖਿ ਪਲੇ ਨਾ ਪ੍ਰਭੂ ਦਾ ਨਮਸਕਾਰ ਸਤ ਸਤ ਸਤਿ ਸ੍ਰੀ ਸਾਇਦਾ ਤੁਜਾ ਜਾ ਪਦਾ

या ध्याुधे गुरु दृश्यया आयानन्द सुखे गीताया हरे गुणगाया पकटो सुपिसारा अनुसयात्र कुमारा भावाये पाल सदा सस्वरूपम् चिदानं चकस्तम् जगत्स्वम् भवस्थान संहारेतु स्वभक्ते छयामानुशङ्करशयन्तम् तमामेश्वरं स गुरुं सायिनादम् भवद्वान् ण्डमेड्यम् मनोवागते तौ मनरध्यानगम्यम् जगदव्यापगन्मेर्गुणत्वा ममावेश्वरं सायद्धुरं साहिनाथम् भवाम् बोधिमगनार्दितानां गृणाम् स्वबादासितानां स्वभक्ते प्रयाणा समुद्धारणा कलसाम्भवन्त नमामेश्वरं सात् त्वरं सायनाथौ सदा निवृक्षस्य भोधात् सुदाश्राविन्ते तमप्याप्रयन्तम् तरुमकल्पवृक्षाधिकं साधयन्त नमामेश्वरं सात् त्वरं सायनादौ सदा कल्पक्षा यदासि आद्र मोले भवद भाववदया समरे आग सेवा नडंगुर वता भक्त वक्त प्रधान नमामेश्वरम सत्कुरम साईनाथम अनेक श्रुतातर क्या लीला विदासय समाश्रुत जातवस्व प्रभावम भवाव श्वरं सा गुरुं साय ना सदामे वाम सदा सा जनय साधं समध्वे जनामो धनं भक् प्रदन्त नमामेश्वरं सा गुरुं साय ना अजल माध्यमेकौ परं ब्राह्म स्वयं सम्भवमरा ममेवावतिरणद्दर्शनासं पुनता प्रभोहमेश्वरप् सद्गुरुं सायिनाथ श्रीकायेष कृपाणिदेकुणाम् सर्वात्प्रदा यशमत्पादरजः प्रभा भवतुलं दातापि वक्ताक्षमः सदभक्त्या शरणं कृताञ्जलिपुटः सम्प्रार्पितोऽस्मि प्रभो श्रीमत् साई नान्यक्षरण्यं मम सायि भक्तकाम विबुध ध्रुमं प्रभुव माययोपहत चेत्तशुद्धय चिन्तया व्यवहर्मिषं मुदारक्षदांशं प्रतिमम् प्रकाश कृपाधपतरौ तमसायिनाथ स्वच्छाय तमपा करोतु उपासनादे वत सायिनाथ स्तवेमयोपा सरिणा स्तु तस्म मनो पादयुगमे भृङ्गकरन्ध लुब्धः अनेक जलमादिपाप संशयो भवेद् भवत्पाद सरो दर्शाय श्रवस्व सर्वानपराधपुञ्जकाय प्रसेद साय सर्गुरोदया सायनाथ नरना हृदगोत चित्ता सततञ्च भक्त्या संसार जयदृतौ धमनिर्गतास्ते कैवल्यधाम परमौ समवाप्तु वन्दे स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तन्मनाः सदा स्वर्गरो साईनाथस्य कृपा पात्रं भवेत् ध्रुवम् कर करण कृतं वायजं वा जंवा श्रवण नयन वा मानसंवा पराधम् विधम विहितं वा सर्वे तक्षमस् जय जय करुणाध्ये श्रीप्रभा सायनाथ श्री, श्री सचिलानन्द सद्गुरु सायिनाथ சு சச்சிந்த சாயிநா